बोले श्री विष्णु भगवान के, बोले एकादशी मैया के, बोले श्रीमद् भगवत गीता जी की जय। मैं अवधेश कृष्ण आचार्य, मेरे साथ में राहुल आचार्य, श्री मंदिर के माध्यम से प्राचीन श्री विष्णु मंदिर मथुरा में आज तारीख 11 दिसंबर सन 2024 दिन बुधवार मार्गशीर्ष शुक्ला मोक्षदा एकादशी के पावन पर्व पर एवं श्री गीता जयंती के पावन अवसर पर श्री मंदिर के माध्यम से आप जिन भक्तों ने श्रीमद् भगवत गीता जी पाठ, एकादशी व्रत कथा, श्री विष्णु सहस्रनाम पाठ के साथ में चढ़ावा पूजा में पंचमहाभेंट अर्पण, आरती की सेवा, केला, तुलसी, लड्डू, पीला कपड़ा की चढ़ावा, चना दाल की सेवा, गुड़ चना की चढ़ावा सेवा में आपने जो अर्जी लगाई है वह पूजा, चढ़ावा पूजा हम प्रारंभ करने जा रहे हैं। यह पूजा प्राचीन श्री विष्णु मंदिर में भगवान श्री नारायण के सम्मुख, चतुर्भुज रूप के सम्मुख आपकी यह चढ़ावा पूजा प्रारंभ करने जा रहे हैं। आइए इस पूजा को प्रारंभ करते हैं। बोलो श्री विष्णु भगवान की जय। हस्ते गंधाद्रव्यञ्चादाय संकल्पं कुर्यातः। ओम तस्य श्री विष्णु तरुर्वाच्यः त्रिवारं विष्णुं विष्णुं स्मरेतः। श्रीमद्भगवतो विष्णुराज्ञापवर्तमानस्य अद्यं प्रादेशी श्वेतवारः कल्पे वैवस्वनं मंत्रे अष्टामस्तमे युगे कलुगे प्रथम जने लोके बौद्धावतारे प्रदेशे नाम प्रदेशे उत्तर प्रदेशे आगरा मंडले मथुरा जनपदे श्री दीर्घ विष्णु मंदिर प्रांगणे देव ब्राह्मणम को नाम संवत्सरे कालुक नाम संवत्सरे सम्मत 2081 साके 1946 मासानाम मासोत्तमे मासे पुण्य पवित्र मासे मार्गशीर्ष मासे शुभे शुक्ल पक्षे व्रतन्यायाम श्री मोक्षदा एकादशी पर्वे श्री गीता जयंती पर्वे अमुक वासनानुतायाम बुध वासनानुतायाम शुभ नक्षत्रे यजमानस्य अमुक गोत्र उत्पन्नो अमुक नामने यजमानस्य। माँ कमला गौर काश्यप माँ कमला गौर काश्यप यूपी जी की तरफ से गीता जी का पाठ पंचमा भेंट चढ़ावा। ओम अनंत विजयम राजा कुंती पुत्रो युधिष्ठिरः नकुलः सह देवस्य शुगुशमणि पुष्पको कायश्च काश्यश्च परमेश्वास शिखण्डी च महारथः दृष्टधुम्नो विराटश्च सात्तकीशा पराजितः द्रुपदो द्रौपदेयाश्च सर्वस पृथिवीपते सौभद्रश्च महाबाहु शङ्कान् दद्भु पृथक् पृथक् स घोषो धातराष्ट्रश्रणाम् हृदयानि व्यधारयत नवश्च पृथिवी चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रः कपिध्वजः प्रवृत्ते शस्त्र सम्माते धनुरुद्यम्य पाण्डवः ऋषिकेश तथा वाक्य मिदुमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युतः यावदेतान् निरीक्षेऽहं योद्धकामानवस्थिनान् केर्मया स योद्धव्यमस्मिन्नरळ समुद्ममे योऽस्य मानान् वेक्षेऽहं य एतेऽत्र समागताः धातराष्ट्रश्च दुर्बुद्धि युध्यं प्रिय चिकीर्षणव। ओम संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमः भीष्मद्रोण प्रमुखतः
सर्वेषां च महीक्षिताम् उवाच पार्थः पश्येतान् समवेतान् कुरुनितये तत्रा पश्य स्थितान् पार्थ पित्रे नथ पितामहान् आचार्यन् मातुलभ्रातृ पुत्रान् पौत्रा सखीस्ततः श्वशुरसुरहृदयश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टुः विषेदन्येदमब्रवीत् अर्जुनवाच दृष्टमेव स्वजनं कृष्ण यस्तु समुपस्थितं सीदन्ति मम गात्राणि मुखं च परे सुस्यति विपयुश्च शरीरे मे रोहर्षश्च जायते गाण्डीवं स्रसति सहस्ता त्वक्षैव परिहद्यते न च चक्रुम्यवस्थातु भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नु राज्ये गोविन्द किं भोगे जीवेतेन वा येषे मर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च यत इमे वसिता युद्धे पाण्डा स्वक्त्वा धनानि च आचार्य पितरः पुत्राः तथैव च पितामह मातुला श्वशुरा पुत्राः स्यालाः सम्बन्धिस्ततः एतान् हन्तुमिच्छामि ग्रन्थोऽपि मधुसूदनः अवेत्रलोक्य राजस्य हेतु किं नु मही कृते निहत्य धृतराष्ट्रस्य का प्रीति स्वजनार्दनः पापमेवाश्रयेदस्मान् हत्वेतानात्तायिनाम् तत्राहरार्ता वयं हन्तु राष्ट्र स्वबान्धवान् स्वजनं हि कथं हत्वा शुकिनः स्याम माधवः अध्येयध्येप्येते न पश्यन्ति लोभोपहनचेतनः कुलक्षयकृतं दोषं मित्रदोर्हि च पातकम् अथं च ज्ञेयमस्माभिः पापादस्मान्नितीर्तुमः कुलक्षयकृतं दोषं पश्यद्वीर्यजनार्दनः कुलक्षये प्रणश्यन्ते कुलधर्मा सनातमा धर्मे नष्टे कुलं कृष्ण मधर्मोऽभिभवत्युतः अधर्मा विभवात्कृतः कृष्ण प्रदुष्यन्ते कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वा वर्णशङ्करः शङ्करो नरकायैव कुलघ्नाना कुलस्य च पन्ति पितरो येषा लुप्तपिण्डोदकक्रिया दोषैरेति कुलघ्नाना वर्णशङ्करकारके उत्थ्याजन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुप्याणां जनार्दनः नरके नियतं वासु भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तु व्यवस्थिता वयं यद्राज्य सुखलोभेन हन्तु व्यसनमुद्यता यदि माम प्रतीकार महशस्त्र शस्त्रपाणयः राष्ट्रारणे हन्तु हन्यु तस्मै क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः शङ्के रथो पश्ये उपाविशतः विसृज्य ससरं चापं शोकसंविग्रहमानसः प्रथमोऽध्याय समापन। ओम बोलिए श्रीमद्भागवत गीता मैया की जय। अथ द्वितीयोऽध्याय। संजय उवाच तं तथा कृपयाविष्ट मसुपूडाकुलेक्षणं विषेदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वा कश्मलमिदः विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्य मकीर्तिकरमर्जुनः क्लेव्यमास्मगमः पार्थ नेतत्त्वयुपपद्य मे शूद्रं हृदय दुर्बल्यं व्यक्तुतिष्ठ परन्तमः। अर्जुनवाच कथं भीष्महं
संख्ये द्रोणं च मधुसूदनः येषुभिः प्रतियोष्यामि पूजार्हा वरेसूदनः गुरुन् हत्वा हि महानुभावा श्रेयो भोक्तु भिक्षमपि हलोके अत्वार्थ कामास्तु गुरुनिहते पुञ्जीयं भोगारुधिरप्रदिग्धानः न चेतदुदः करततो गरीयो यद्वा ये जयेम यदि भानो जयेषु जयेयु ता याने वहत्वान् जीवीवसामः स्ते वस्तुता प्रमुखे धातराष्ट्रः कर्पण्यदोषोपहत स्वभावः पृच्छामि त्वं धर्ममसम्मूढचेताः श्रयश्चेयः स्वान्निश्चितः ब्रूहि तन्मे शिस्तस्तेऽहं साधि मां त्वं प्रपन्नं न हि प्रपश्यामि ममापनुद्याः ध्यक्षुकमुञ्छु सळमिन्द्रियामास आवाप्य भूमा वसन्मं वृद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जवाच एवमुक्त्वा ऋषिकेशो गुडाकेश परन्तपः न योध्यति गोविन्द मुक्तां तूष्णी बभूवः तमुवाच ऋषिकेश प्रसन्ननिव भारतः सेनयोरुभयोर्मध्ये विषेदन्तमिदं वच श्रीभगवानुवाच अशोच्यानवशोषश्च ये प्रज्ञा वाशस्य भासते गतासु न गतासुश्च नानुशोचन्ति पण्डिताः न चेन्न त्वेवाचं वाहं जातु नासं न त्वं नेमे जनादिद्धिपाः न चैवं न भविष्यामः सर्वे वयमतः परः देहिनो निमत्व देहे कौमारं यौवनं जनाः तथा देहान्तमार्यस्य ततः दुय्यततः मात्रा पश्यार्थ कौन्तेय शीतोषः सुखदः सदाः आगमापनीयोः नित्यास्तास्ते सञ्च भारतः यं हि न वाक्यस्तेति पुरुष सर्षवः समुदुःख सुखं धीरं सोमृतत्वा कल्पते नासतो विद्यते भावो नाभावो विद्यते शतः उभयोरपि दृष्टोऽन्तः नयोस्तत्त्वदर्शितः अविनाशी तु तद्विद्धि येन सर्वमिदं ततः विनाशमव्ययस्यास्य न चिन्तर्गकर्मुकः हन्तवन्तः इमे देहा नित्यस्योक्ता शरीरः अनाशिनो प्रमेयस्य तस्माद्विशिष्य भारतः य एनं वेति हन्तारं यस्येनं मन्यवेहत उभो तो न विश्यामि न जायं हन्ति न हन्यते न जायते विम्नयो वा कदाचित् न्यायं भूत्वा भविता वा न भूयः अजो नित्यं शाश्वतोऽयं पुराणो न हन्यन्ते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येन मजमव्ययं कथं स पुरुष पार्थ कं घातयति हन्ति कमः वासांसि जीर्णानि यथा विहाय नवानि गृह्णान्ति नरोपराणि तथा शरीराणि विहाय जीर्णा निन्यानि संयाति नावानि देहे नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावनः न चैनं क्लेदयन्त्यापो न शोषयति मारुत अच्छेद्यो यमदायोः क्लेयो शोष्य एव च नित्यं सर्वगतस्ताणु प्रचलोऽयं सनातनः अव्यक्तो यमचिन्तो यमविकार्यो यमुच्यते यस्मादेवं विदित्वेन नानुनोचेतुमोर्हसि अतं चैवं नित्याजातं नित्यं वा मन्यते कृतं तथापि त्वं महाबाहो एवं शोचे मुदुतुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म कृतस्य च तस्मात् परिहार्यते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारतः अव्यक्तनिधनान्येव तत्र का परिदेवनाम् आश्चर्यवत् पश्यति कश्चिदेनेन पाश्चर्य बद्धति तथैव चान्यः आश्चर्यवच्चेमन्यः शृणोति श्रुत्वाप्येनं वेदं न चैवं कश्चितः
देहि नित्यमवद्यूयं देहि सर्वस्य भारतः तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स स्वधर्ममपि चावेक्ष न किच विकल्पितुमर्हसि धर्म्याणि शुद्धयोग्येयोन्य तक्षिणी यस्य न विद्यते यदृच्छया चोपपन्नभं स्वर्गद्वारा मपावृतः शुकिनः क्षत्रियः पार्थ लभते युद्धमीदृतः अतः चेत्त्वामेवं धर्म्य सम्यग्रावणं करिष्यति तदा स्वधर्मं कीर्ति च हेत्वा पापं वाप्स्यसि तन्कीर्ति च विभूतानि कथचित्सन्ति ते व्यया सम्भावितश्च कीर्ति मरणा दतिरिष्यतिः भयाद्रणादुपरतं पश्यन्ति त्वं महारता येषां शं त्वं बहुमदो भूत्वा यास्यसि लाघवम् आवाचवादाश्च बहून्वतिष्यति तवाहितः निन्दन्तस्तमर्थ ततो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा वेदसि महि तस्मात् तिष्ठन्ति कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यथा पार्थ कर्मबन्ध प्रहास्यसि नेहा विक्रमनाशुस्ते प्रत्यवासो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भया व्यवसायात्मिकां बुद्धि रेकेऽहं कुरु नन्दनः बहुशाकायानन्ताश्च बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चिता वेदवान्तरतां पार्थ वा नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्मफलप्रदा क्रिया विशेष बहुला भोगेश्वर्यगतिं प्रीति भोगेश्वर्य प्रसक्तानां प्रयाहृत चेतसमः व्यवसायात्मिकां बुद्धिं समाध्यो न विधीयते त्रिगुण्य विषया वेदा निर्गुण्यो भवार्जुनः वेदुर्यो नित्य सत्त्वस्तो निर्योगक्षेमगात्मनः यावन धर्म उदपाने सर्वतः सम्प्लुतोदतेः तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानत कर्मणेवाधिकारस्ते मा फलेषु कदाचन मा कर्म फल हेतुर्मूर्माते संगोस्त्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जयः सिद्धसिद्ध्यौ समो भुक्तो समन्त्वं योग उच्यते दुरेण यवरं कर्म युद्धयोगान् धनञ्जय बुद्धो सरल मनविच्छ कृपणा फल हेतवः बुद्धियुक्तो जहाति उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योग कर्मसु कौशलः कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छत्यनामयः यदा ते महुकलितं बुद्धिर्व्यतितरिष्यति तदा गन्तांसि निर्दीर्दं श्रोतव्यश्च श्रुतस्य च श्रुतिविप्रपितपन्ना ते यदा स्तासि निश्चलाः क्षमावलचला बुद्धिस्तदा योग समाप्यसि अर्जुनवाच स्थितप्रज्ञश्च का भाषा समाधिशस्तकेशवः स्थितति किं प्रभासेत किमाश्रित ब्रवीत किं श्रीभगवानुवाच प्रजयाहिति तथा काम सर्वान् पार्थ मनोगतान् आत्मन्येवात्मनः तुष्ट स्थिरप्रज्ञा तथोच्यते दुःखेष्वनुद्विग्रं नः सुखेषु विगतस्पृतः वितराग भयक्रोध स्थितति
मुक्तिरुच्यते यः सर्वात्रार्णवे स्त्रीः शस्त्रात् प्राप्य शुभाशुभं नाविनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिताः यदा संहरति चायं कूर्मोऽङ्गान्यव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तज्ञस्य प्रज्ञा प्रतिष्ठिताः विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्ज्यरसूप्यश्च परं दृष्ट्वा निवर्तते यततो यापि कौन्तेय पुरुषस्य विपश्यतः इन्द्रियाणि प्रमातीनि हरन्ति समं मनः तानि कर्माणि संसम्य युक्त आसीत् मत्पर वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायति विषयान् पुंसः संगस्ते पुषुपजायते सा संगा संजायते कामः कामान् क्रोधो विजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृतिभ्रासाद् बुद्धिनाशो बुद्धिनाशा प्रमण्यते रागद्वेष वियुक्तेषु विषयानिन्द्रियेश्वरः आत्मावश्ये विवृद्धि आत्मा प्रजादनमदि गतिः प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रशंसेतसु यासु बुद्धि पार्यवतिष्ठते नास्ति बुद्धिरयुक्तश्च न चायुक्तश्च भावनाः न भावावयत शान्ति रसान्तश्च कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोर्निवर्तयते तदयस्य हरति प्रज्ञा वायुर्नाम विभावभिः तस्मादश्च महाबाहो प्रहितानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्या जागृति संशयमि यस्यां प्राजागृति भूतानि सा निशा पश्यतु मुनिः आपूर्यमाण मचल प्रतिष्ठितं समुद्रमापः प्रविशन्ति अद्भुतः तद्वत् कामायं प्रविशन्ति सर्वे ये शान्ति शाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमाश्रिसन्ति निःस्पृहः निर्ममो निरहङ्कार स शान्तिमधिगच्छति एषा ब्राह्मी स्थितः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाण मृच्छति प्रथमो द्वितीयोऽध्याय समापन बोली श्रीमद्भागवत गीता मैया की जय अर्जुन तृतीयोऽध्याय अर्जुनवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दनः तत्किमं कर्मणि घोरे मां नियोजयसि केशवः व्यामश्रेणेव वाक्येन बुद्धिमोहयसीव मे तदेकं वद निश्चित्य येन श्रेयो हमाप्नुयामः श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्माणमनारम्भा नेकर्मण्य कर्म्य पुरुषो श्रुतिः न च संन्यासनादेव सिद्धि समधिगच्छति न हि कञ्चित् करणमपि जातु तिष्ठन्य कर्म कृतः कार्यते यावश कर्म सर्वप्रकृतिर्जैर्गुणैः कमेन्द्रियाणि संसम्य यस्ते मनसा स्मर इन्द्रियार्थान् विमूढात्मा विद्याचार स उच्यते यात्वेन्द्रियाणि मनसा नियम्यारभतेऽर्जुनः कर्मेन्द्रिये कर्मयोगमसक्तः स विशिष्यते नियतं कुरु धर्म त्वं कर्म ज्यासो या कर्मणः शरीरयात्रापि च तेन प्रसिद्ध्यते कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचरः सह यज्ञा प्रजा दृष्ट्वा पुरोवाच प्रजापति अनेन प्रसवेष्यध्व मेषभूस्त्विष्टकामदुःखः देवान् भवातानेन ते देवा वस्तुवः परस्परं भवयन्तं सेय परमवाप्स्यतः इष्टान् भोगा
निष्ठान् भोगान् वो देवा दास्यन्ते यज्ञ भाविताः तेन्तान् प्रदायुर्भ्यो यो मुक्तेस्तेन एव सः यज्ञविष्टासु न सन्तो मुच्यते सर्वकिल्बिषि भुञ्जति ते त्वगं पापा ये पञ्चन्त्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्यसम्भव अज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भव तस्मात् सर्वगतः ब्रह्म नित्यं यज्ञे प्रतिष्ठिता एवं प्रवर्ति चक्रं नानुवर्तयति हय अगानुरुध्य रामो योगं पार्थं संजीवित यस्मात् त्वरितिरेव स्यादात्मा तृप्तश्च मानवः आत्मनैव च तन्तुष्ट सृज कार्यं विद्यते नैवं तस्य कृतेनार्थो नाकृतेन कञ्चनः न चाच सर्वभूतेषु कञ्चिदर्थ्यव्यपाश्रयः तस्मात् असक्तसन्ततं कार्यं कर्म समाचरम् असक्तो कर्मं च परमाप्नोति पुरुषः कर्मणैव संसन्धिध्य मासता जनसाकादयः लोकसङ्ग्रमेवापि कस्म कर्म गुहरस्तिः सद्यदाचरति श्रेष्ठ ततदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थस्ति कर्तव्यं स्त्रुलोकेषु किञ्चनः नानवाप्तमवाप्यन्ते वर्त एवं च कर्मणि यदि यायं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तानुवर्तन्ते मनुष्यां वर्तं पार्थ वार्षवः उसी देयुर्मे लोका न कुर्या कर्म ते अतः संग्रहस्य च कर्ता स्यामपन्यामि प्रजाः शक्ता कर्मणि विद्वासो यथा कर्मन्ति भारतः कुर्याद्विस्तदा आसक्त्या चिकीर्ष्य सुरलोकसंग्रहः न बुद्धिर्वेदं जनयेदज्ञानां कर्मसङ्गीनां यो जोषस्य सर्वकर्माणि विद्वान् युक्तं समाचरः प्रकृते क्रियमाप्नादि गुणे कर्माणि सर्वशः अहङ्कारं मूढात्मानं कर्तामपि हम मन्यते तत्त्ववितु महाबाहो गुणकर्म विभागते गुणागुणेषु वर्तन्ते इति मत्वा न संशयति प्रकृते गुणसम्मूढा संजते गुणकर्ममः तान् कृष्ण विदो मध्वा कृतस्य विचालयति हित मयि सर्वाणि कर्माणि शन्यस्त्राते चमेतसाः सदाश्री कर्म भूत्वा युद्ध स्वयं विगस्वरः ये मे मत विभं नित्य मनुर्तिष्ठन्ति मानवः मद्वर्ताम भविष्यसि मुच्यते तेऽपि कर्मभिः ये तु तदम्भूयश्चे नानुतिष्ठन्ति मे तमं सर्वज्ञानविमूढास्ता विनुदे नाष्टचेतनः ददृशां चेतसे स्वस्या प्रकृते ज्ञानवानपि प्रकृते यान्ति भूतानि निग्रह किं पश्यति इन्द्रियाशेन्द्रियार्थार्थो रागद्वेषाविवस्थिताः तयोर्न्यः वशमागच्छेतुः ह्याश परिपन्थिनः ये श्रेया स्वधर्मो विरुष्टाः परधर्मानुष्ठिताः स्वधर्मनिधनं श्रेयः परधर्मो भयावह अर्जुनवाच अथ केन प्रवोक्तोऽयं पापं चरन्ति पुरुषः अनिश्चन्द्रवाणेय बालादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष राजोगुण समुद्भवं महासनो महापामां विद्यनपि विवेरिकां धूमेनाव्रियते वह्नि यथार्धसो मलेन च यतोल्बेनावृतो गर्भस्ताततेनावृतः आवृतं ज्ञानमेतेन ज्ञानिनो युक्तवोषधः कामरूपे कौन्तेय पुष्पे रणने च इन्द्रियाणि मनोबुद्धिश्च तिष्ठादीनमुच्यते एतेर्मोह शेष ज्ञानमापृतदेहिनां तस्मात् त्वम् इन्द्रियाणाद्यो निम्यः भारतवर्षभः पापमानं प्रजदेह्योनं ज्ञान विज्ञान संयनः इन्द्रियाणि पाराण्याहुरिन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्बुद्धे परस्ततु यः एवं बुद्धे परं बुद्ध्या संसिद्ध्यात्मानमात्मनः जैसस्तु महाबाहो कामरूपं दुराश्रम तृतीयोऽध्याय समापन। बोले श्रीमद्भगवद्गीता मैया की जय। अथ चतुर्थोऽध्याय श्री भगवान
भगवानुवाच इमं विवस्वते योगं प्रोक्त वाहनमव्यहं विश्वस्मान्मविप्राह मनुरिश्वा कवि ब्रवीतः एवं परम्परा प्राप्तमिमं पार्जययुदुः सकालेनैव महता योगो नष्ट परन्तपः स एवायं मया तेयं तिध्यं योग प्रोक्तं पुरान्तरः भक्तोषि मे सकाशेतिः रहस्यं ह्योतदुत्तमः अर्जुनवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेव जानीयां तस्मादो वियुक्तवानितः श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तवार्जुन चार्जुनः चान्यहं वेद सर्वाणि न त्वं विद्य परन्तमः जपो विषण्ययात्मा भूतानामीश्वरोऽपि जनः प्रकृति स्वामादिष्टाय सम्भवाम्यात्ममायतः यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमवर्थस्य यदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय दुष्कृताः धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यमेव यो वित्तदसुतः त्यक्त्वा देहं पुनर्जन्म नेति मामेव योर्जुन वीतरागामय क्रोधा जन्म मन्मया मां पाश्रित्य बहवो ज्ञानवशा पूता भागवता ये यथा मां प्रपद्ये तास्तथैव भयाम्यहं मम भवत्मरानुवर्तिन्ते मनुष्यां पार्थव सर्वशः कांशतः कर्माण सिद्धि यजन्त इह देवता विप्रमे मानुषे लोके विदर्भवति मर्जनाः चतुर्वर्ण्य मया सृष्ट गरुडकर्मी विभावगति तस्य कर्तारवीमा विद्य कर्तारमं विवस्यतः न मां कर्माणि लिप्यन्ति न मे कर्मफले प्रिया मिति मां यो विभञ्जानि कर्म विञ्जन बध्यते एवं ज्ञात्वा कृतं सर्वं नित्यं कर्म पूर्वैरपि ममुष्यति कुरु कर्मैव तस्मात् त्वं पूर्वन्तरं कृतः किं कर्म किमत्वेदि कवयो कर्मप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यञ्जात्वा मोक्षयेषु महः कर्मणो हि बोध्यव्यहं च विकर्मकः अकर्मणश्च बोध्यश्च गहना कर्मणो गतिः कर्मण्य कर्म च कर्मयः पश्ये कर्मणि च कर्मयः स बुद्धिमान्मुनोपेषु स युक्तः कृष्ण कर्म कृतः यस्य सर्वे समारम्भा शुकास काम संकल्पवर्जिताः ज्ञानाग्नि गन्धर्व कर्माणां तमावुः पंडितं बुधः त्यक्त्वा कर्म फलासंगम नित्यतृप्तो निराकृतः कर्म व्यक्ति वृतोऽपि नैनं किंचित रोदिति सः निराश्रित्य चितात्मानं त्यक्त सर्वपरिग्रह सारिणं केवलं कर्म कुर्वन्यां तोऽप्नि किल्बिषः यदिशावाशिष्टो च तद्वातितो विमत्सरहं समं सिद्धावसितो य च कृत्वापि न विबध्यते गतसङ्गस्य युक्तश्च ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मणैव चेतेन गन्तव्यं ब्रह्म कर्म समाधिनः देवमेवा परे यज्ञं योगिनः पर्युपाश्रितः ब्रह्मज्ञावपरे यज्ञं यज्ञे वेणोपयोर्द्वये श्रोतादि निद्रियाण्यन्ये संयमाग्निजुह्वतिः शब्ददीन्विषयान्य इन्द्रियाग्निजुह्वयतिः सर्वाणि दिव्यकर्माणि प्राणकर्माणि चापरे आत्मसंयमनोमयोग्राण्यो जुह्वति नानदीपतेः द्रव्ययज्ञा सवो यज्ञा योगियज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च एतदयः संसितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापनगतिं रुद्ध्वा प्राणायामप्रायतः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽपि यज्ञविदो यज्ञविपथे कर्मकलासुनां यज्ञविष्टामृतभुजो यान्ति ब्रह्म सनातनः नायं लोकस्य यज्ञश्च कुतोऽन्यं कुरु सत्तमः एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखिः कर्मजान् विद्धि तान् सर्वा नैव ज्ञात्वा विमोक्ष्यते श्रेयान्द्रव्यक्तमय्याद्य यानि संशय परन्तपः सर्वकर्माखिलं पार्थं ज्ञाने परे समाप्यते तद्वितं प्रणिपातेन परे विष्णे शिवयः उपदेयश्च ते ज्ञानं ज्ञानसत्त्वदर्शितः
यज्ञात्वा न पुनर्मोह मेवं यज्ञासि पाण्डवम् येन भूतानि शेषश्च द्रक्ष्यात्मनो मयि अपि चेतस्य च पापेभ्यः सर्वेभ्यः पापकृतश्च सर्वज्ञानवलेनैव कृतिजं सन्तरिष्यति यतेदासि समिद्धो ग्निर्भस्मान् कुरु जनः ज्ञानेऽग्निः सर्वकर्माणि भस्मसात् कुरुताः न हि ज्ञानेन सन्दृशम् पवित्रामिह विद्यते तस्वरं योग संसिद्ध कालेनात्मनि विद्यते श्रद्धावलम्बते ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्धा परां शान्ति मचिरेणाधिगच्छति यज्ञश्चादायशः संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योग संन्यास्त कर्माणं ज्ञान संशयः आत्मावन्तं च कर्माणि निवर्धन्ते संशयः तस्मादज्ञान संभूतं हृत्सं ज्ञानानिसात्मनः चित्वेनं संशयं योग सा योग मातिष्ठोष्टे च भारत। चतुर्थोऽध्याय समापन। बोलिए श्रीमद्भागवत मैया की जय। ओम अथ पंचमोऽध्याय अर्जुनवाच संन्यासं कर्मणः कृष्णः पुनर्योगं च संस्थितिः यद्येयं एतयोरेकं तन्मे ब्रूहि निश्चितिः। श्रीभगवानुवाच संन्यासं कर्मयोगश्च यः श्रेयसकारवुभोः यतो तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यतिः। इह श्रेयः ज्ञेयः स नित्यः सन्न्यासी यो न द्वेष्ट न काङ्क्षतिः निर्द्वन्द्वो हि महाबाहो सुखं बान्धात्मुच्यते। संख्ययोगो पृथक्बलाः पृथवन्ति च पण्डिताः एकमप्यासदाकं यमृदयो फलः सत्यासते प्रावशिष्टानं स्तोतो गम्यते एकं च योगं च यः पश्यन्ति स पश्यति सत्रासु दशु महाबाहो दुःखमापु मयो कृतः योगयुद्धो मुनिर्ब्रह्मा न चिरेणाधिगमति योगयुद्धो योगात्मा तु विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न विलिप्यते एव किञ्चित् करोमीति युक्तो मन्येन तत्त्वतिः पश्य भूस्व प्रशस्यञ्जग्नः छास्व परसुता प्रलन्विसृण्यवभूनिश्च योजितः इन्द्रियाणीन्द्रियार्थेषु वर्तन्तः इति धारयनः ब्रह्मण्यधाय कर्माणि संज्ञा त्यक्त्वा करोमि यः लिप्यते न स पापेन पद्मपत्राभिमाभवः कायेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं कृत्वा आत्मविशुध्यते युतः कर्मफलं त्यक्त्वा शान्तिमाप्नोति निष्ठिकम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनुष्यः शस्त्रान्यास्तेन सुखं बसिः नवद्वारे पुरे देहि नैव कुर्वन्न कार्यतः न कर्तव्यो न कर्माणि लोकस्य सृजाय प्रभुः न कर्मफलसंयोग स्वभावेन प्रवर्तते नादन्ते कस्यचित्तात्मं न चैवं प्रकृतिर्विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्मतः ज्ञानेन तु तत् ज्ञानं येषां नासीतमात्मनः तेषामात्मेन्द्रियज्ञासं प्रकाशयसि तत्परं ततो बुद्ध्यजिदात्मातः सन्ति निष्ठास्तव परायणाः गच्छन्त्य पुनरावृत्ति ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्रह्मणि गविहस्ति शुचि सुनि चैव स्वपाकी च पंडिता समदर्शिना एव ते निविष्ट सर्गो येषा साम्ये स्थिता मनः निर्दोषं हि समं ब्रह्म तस्मादं ब्रह्मणि ते स्थिताः। ओम न प्राप्य नोषित प्रावसात्पितहं स्थित बुद्धि समूढ़ो ब्रह्मविदं ब्रह्मस्थितः ब्रह्मस्वेपि ब्रह्मसक्तात्मा विन्दत्यात्मयसुतहं स ब्रह्मयोगयुक्ता तां सुखमक्षय मस्मन्ते ये स्मरज भोगाः दुःखभोगश्चैव च एव ते आद्यन्त्वन्तः कौन्तेय न तेषु रमते बुधः सकृति हेन यो सोडु प्रक्ष्वरीररि विमूढताहं कामक्रोधोद्भवं भवं वेगं न स युक्तं स सुखी नरः यो योऽन्तसुखो
योऽन्त सुखोऽन्तरात्मास्त तान्त्रयोते तदेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभते ब्रह्मणि निर्वाणं ऋष्यः क्षीर कल्मषां छिन्नद्वेषा यतात्मानं सर्वभूतहिते रताः कामक्रोधवियुक्तो वा वियुक्तो नाम यतीनां यतये चेतसां भक्ति भवितो ब्रह्मनिर्वाणं वर्ततेव विदितात्मनः स्पर्श्या कृत्वा यदि वार्यावश्यतुरुच्चै वान्तरे भुवो प्राणापानो शमो कृत्वा नासाभ्यन्तरचारिणः इन्द्रिये यमो बुद्धिर्मुनिर्मोक्षपरायणः विगतेशाभयक्रोधो यः सदा मुक्त एव सः युभोक्तारं यज्ञतपस्सः सर्वलोकमहेश्वरः सुहृदं सर्वभूतान्मा ज्ञात्वा मां शान्ति रक्षति। पंचमोऽध्याय समापन। बोलिए भगवत गीता मैया की जय। अथ षष्ठमोऽध्याय श्री भगवानुवाच अनासतः कर्मफलं कार्यं कर्म करोमि यः सन्न्यासी योगी च न निरग्नि चाक्रिय। षष्ठमोऽध्याय श्री भगवानुवाच अनासतः कर्मफलं कार्य कर्म करोति यः स सन्न्यासी च योगी च न निरग्नि चाक्रियः। यं सन्न्यासमिति बाहु योगं तं बुद्धि पाण्डवः न ज्यासन्न्यसङ्कल्पो योगी भवति काञ्चनः। आरुरुक्षोर्मुने योगं कर्म कारणमुच्यते योगारूढश्च तस्यैव समः कारणमुच्यते यदा हि योऽन्धे यदा इन्द्रियार्थेषु न कर्मण्यसु संजितः सर्वसङ्कल्पः सन्न्यासी योगारूढस्तदुच्यते उदरेदात्मनन्नात्मानं नात्मानमवसायति आत्मेव यात्मनो बन्धुरात्मेव रिपुरात्मनः बन्धुरात्मनः संस्थितः येनात्मे वात्मना जितः अनातान शत्रुत्वे वर्तेतात्मेव शत्रुवतः जितात्मनः प्रशास्तस्य परमात्मा समाहितः शीतोष्ण दुःखीषु तथा मानापमानयोः ज्ञानविज्ञान तृप्तात्मा कुटः स्तो विजितेन्द्रियः युक्तं नित्योच्यते योगी समलोकाष्ट समलाक्षिञ्चनः सुमित्रायुदासीनः मध्यस्थिद्वबन्धुषु साधु स्वपि च पापेषु समबुद्धिर्विवश्यते योगी युञ्जित यतात्मात्मानं रहति स्थितः एकाकी यत चिन्तात्मा निराशिर परिग्रह शुचो देशे प्रतिष्ठाम्यः स्थिरमान समात्मनः नात्युचितं नातिनीचं चैनाजिनकुशोत्तरः तत्रैकाग्र मनः कृत्वा यत चितेन्द्रिय क्रियः उपविश्यासने कुञ्जा योद्यो गामविशुध्यते शमं कायशिरो ग्रीवं कारणीयञ्चलस्थिरः सम्प्रेक्ष्यं नासिकाग्रहं स्वं दिशा नवलोकयतः प्रशान्तात्मा विगत वीर्य ब्रह्मचारी व्रते स्थितः मनः संयमः कञ्चित्तो युतम् आसीत् तत्परः युञ्जयन्यैव यदात्मानं योगी नियत मानसः शान्ति निवरणा परमाहं यस्मदातिमगच्छति नत्यर्च सर्वतः सुयोगोऽस्ति न चैकान्तमनुसृतः न चाति स्वप्रशीलस्य जाग्रतो हि चैव चार्जुनः युक्ताहार विहारश्च युक्तचेतश्च कर्मसु युक्त स्वप्नावदोषश्च योगो भवति दुःखाय यदा विनीयतं चेत् मात्मन्येवावतिष्ठते निष्पृह कर्मकामेभ्यो युक्त नित्योच्यते तदा यदा दीपो निवातस्थो निङ्गते शोपमा स्पृहः योगिनो योगितस्तस्य युञ्जते योगमात्मनः यतो परमते चित्तं निरुद्धितं योगसेवया यत्र तेवा यत्र चैवात्मात्मानं पश्यत्मात्मा तुष्टिः सुखमात्यन्तिकं योध्य बुद्धिर्ग्रामहतीन्द्रियः वेति यत्र च न चैवायं स्थितं चली तत्त्वतः न लब्धा च वर्षा परं लाभं मन्यवेनादितं ततः यस्मिन् निशितो दुःखेन गुरुणामपि चिन्वादिते चिलाल्यते तं विद्यात् दुःखसंयोग वियोगं योगसञ्चदः न संजयेन युक्तव्यो योगो निर्वणचेतसः सङ्कल्प प्रवान् कामा स्वस्त्या सर्वान् शेषतः मनसेन्द्रिया विविनश्य समन्ततः शनेरूपेण मद्व्या धृते
गृहीतमः तस्मास्य मनः कृत्वा किञ्चिदपि चिन्तयेतः यतो यतो निशरन्ति मनश्चञ्चलः मस्तितरः ततस्ततो नियम्येत तात्मान्येव अवशम्यते प्रशान्त मनसं योनं योगिनः सुखमुत्तमम् उपेति सान्तरदेशं ब्रह्मभूत कल्पमशः युञ्जन्येवदात्मानं योगी विगकल्मषं युखेन सुखेन ब्रह्म समर्पयन्त्यं सुखमप्नुषते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनिष्ठते योगे युक्तानां सर्वत्र समदर्शनः यो मां पश्यामि सर्वत्र सर्व एव मयि पश्यतां तस्याहं प्रवणास्यामि न चैवेन पश्यतामः सर्वभूतामेत यो मां भजते गत्वा मासतः सर्वथा सर्व वर्तमानोऽपि स योगी मयि वर्तते आत्मावोपम्यते सर्वतः समं पश्यति योऽर्जुनः सुखं वा यदि वा सुखं योगी परमोपदार्जुनोवाच यो मम योगसुतां प्रोक्तां सम्येव मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थिरः चञ्चलं हि मनः कृष्णः प्रमाथि फलवद्दुरितः तस्याहं निग्रह मन्ये परोढि दुष्कृतः श्रीभगवानुवाच संशय महाबाहो मनोदुर्ग्रहं चलः अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते हंसत्यान्यत्मा योगो दुष्पादं तिहिति मे गति पश्चात्मानं तु वियततः शक्त्यो वाप्तुमुपायतः अर्जुनवाच यतिते सुरतापेतो योगाच लितमानुषः अप्राप्य योग संसिद्धिं काम गति कृष्ण गच्छति कञ्चिन्नो भयं विभ्रष्ट छिन्नामपि कन्नशति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पतिः एतन्मे संशयः कृष्ण तदन्यं संशय चेताना ध्रुवते श्रीभगवानुवाच पार्थनेवेहं नामुत्र विनाशस्य विद्यते न हि कल्याणकृतचिन्द्रुर्गतितां गच्छति प्राप्य पुण्यकृतं लोकान् शाश्वती समां शुचिनाहं श्रीमतां गेहि योगभ्रष्टो विजायते अथवा योगी नामेव कुले भवति धीमताहम् एतद्विहि दुर्लभतरं लोके जन्म यदि दृश्यतः तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं तद् च ततो भूय संसदो कुरु नन्दनः भूर्भोपाविशेषेण तेनैव गृह्यते यथेयावाशुपि सः जिज्ञासुरपतिः योगस्य शब्दब्रह्माति वर्तते यतन्याध्यमसि योगी संशुषि युद्धे विस्मृतः अनेक संयोग याति परां गतिः तपस्विनोऽभ्योऽधिको योगी ज्ञानिभ्योऽपि ममोऽधिकः कर्मविश्चाधिको योगी तस्माद्यो भवार्जुनः योगिनामपि सर्वेषां मद्भक्ते नान्तरात्मनः श्रद्धा वान् भजते यो मां समे युक्त समो यतः। षष्ठमोऽध्याय समापन। बोलिए श्रीमद् भगवत गीता मैया की जय। अथ सप्तमोऽध्याय श्री भगवानुवाच मय्य सक्त मनः पार्थ योग संजय मदाश्रय असंजय समग्रं मां यथा यास्यसि तद्रितः या ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः संजात्वा नेह भूयोऽन्यज्ञातव्यमविष्यतिः मनुष्याणां सहस्रेण कञ्चिदपि सिद्ध्यते यततामपि सिद्धानां कञ्चिन्मामं वेति तन्वतेः भूरिरापो नलो वायुखं मनो बुद्धिरेव च अहङ्कारमिति इति मे भिन्ना प्रकृतिदृष्ट्या अपरेयाम विदत्वात्मा प्रकृति बुद्धि मे पराहं जीवभूता महाबाहो एदं धारते जगतः एतयोधीनां भूतानि सर्वाणि इत्युपराधयः अहं कृतस्य जगतः प्रभवः प्रलसतः मनमत्तः परतरं नान्यक्तिशि तदेधन्यः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणाइव रसोऽहमं सुकौन्तेय प्रवास्मि सचि सूर्ययोः प्रणव सर्वदेवीषु शब्दखे पौरुषं नवम् निषु पुण्यो गंध पृथिव्यो च तेष सहस्रास्मि विभावसो जीवनं सर्वभूतेषु तपश्चामि तपस्विषुः बीजं मां सर्वभूतानां विद्धिं पार्थ सनामृतं बुद्धिर्बुद्धात्मावशिष्य तेजस्ते यस्विनामहं बलं बलवताहं चाहं कामराग विवर्जितं कर्मा निरुद्धो भूतेषु कामोऽस्मि भर्तर्षुः ये चैव सात्विकां भावा राजसता
स्वामसायै मत एवेति तान् विद्धि न त्वं तेषु ते मयि ते त्रिभुर्गणा मयिर्भावे रविवे सर्वमिदं जगतः मोहितं भावे जानाति मामेभ्यः परमप्यः देवी हो सा गुणमयी मम माया दुरत्यजः मामेव हे प्रबन्धे ये मायामिदं तरन्ते न मां दुष्कृतो कृतो मूढा प्रपद्यते नराधमः मायया प्रणिहृतज्ञानाः आसुरं भावनां श्रितः चतुर्विद्या भजन्ते मां जनाः प्रकृति सुकृति नोऽर्जुनः आर्तो विज्ञासुरार्थानि ज्ञानी च भरतर्षभः तेषां ज्ञाने नित्ययुक्तः एकः भक्ति विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रियः उदारः सर्व एवेति ज्ञानी त्वात्मेव मे मतः अस्तित्वहितुक्तः मामे मानुगतिः बहूनां जन्मनामन्ते ज्ञानमान्मा प्रपद्यते वासुदेवः सर्वमिदं यः शमात्मनः दुर्लभं कामेषु यज्ञानां प्रपद्यन्ते न्यदेवताः तं नियतमास्तादं प्रकृतं नियतः स्मय यो यायां तनुं भक्तः श्रद्धया अर्चितुमिच्छति तस्य यस्याचलां श्रद्धा मामेव विददात्मः स तया श्रद्धया युक्तस्त्या राधा न मिह सिद्धिः लभते च ततः कामान् मे ये व्यतानि दतानः अन्तवपुफलं चेषां मद्वत्यल्प मेधसाम देवयजो यान्ति भक्तानां यान्ति मामपि अभक्तं भक्तिमापन्नं मन्यते माम बुध्यतः परम भावे जानन्तो ममाव्यपनमव्रतः नाहं प्रकाश सर्वस्व सर्वस्य योगमाया समावृतः मूढोऽयं नावे जानन्ति लोको भवमव्ययः वेदाहं समतीतानि वर्तमानानि चार्जुनः भविष्यानि च भूतानि मां तु वेद न कञ्चनः इच्छाद्वे समसत्त्वेन द्वन्द्वमोहेन भारतः सर्वभूतानि सम्मोहं सर्वे यान्ति परन्तरहं येषां त्वन्तगतं पापं जनानां पुण्यकर्मणाहं ते तद्वमोक्ष निर्मुक्ता भजन्ते मां दृढव्रताः जरामरण मोक्षाय मामाश्रित्य यन्ति ते ब्रह्म तद्विदु कृष्ण मध्यात्मं कर्म चाखिलः साधिभूतादेवं मां साधिय यज्ञं च ये विदुः प्रणाकालेऽपि च माते विदुर्युक्त चेतसा बोले सप्तमोऽध्याय समापन। बोले श्रीमद् भगवत गीता मैया की जय। अथ अष्टमोऽध्याय अर्जुन उवाच किं तद ब्रह्म किमत्यात्मं किं कर्म पुरुषोत्तमः अधीभूतं च किं प्रोक्तम् अधिदेवं किमुच्यते अधियज्ञ कथं कुत्र देहे किमसुदनः प्रायाणकाले च कथं यज्ञोऽसि नियतात्मनिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संयुतः विधिम् अधिभूतं धरो अधिभूतं शरो वा पुरुषस्याधिदेवतः अधियज्ञो हमेवात्र देहि देयवृतावरः अंतकाले च मामेव स्मरन्त्य मुक्ता कलेवरं यः प्रयायितः स मद्भावं याति नार्थ संशय। नातः संशय यम्यं वापि स्मरन्त्य कलेवरं तम् अमेवेति कौन्तेय सदा तद्भावति तस्मात् सर्वेषु कालेषु ममानुस्मर युध्यशः मय्यर्पित मनोबुद्धिर्मामे वेश्यस्य संशयः अभ्यासयो युक्तेन चेतसा नान्य गामिनः परमं पुरुषं दिव्यं याति पार्थानुचित्तनः कवि पुराणमनुशासितारः मामो मळो रडीयास मनुयोचते सर्वस्य दातारमचिन्त्य रूपः मादित्यवर्णं तमसः परस्तात् प्रणया या काली मनसाचलेन भक्त्या युक्तो योगबले चैव पूर्वो मध्ये प्राणभाविशेष संयतः सतं परं पुरुषमेपितं दिव्यं यदक्षरं वेदविदो ये वदन्ति विसन्ति यद्तयो वितरागा यदि सन्तोः ब्रह्मचर्य चरन्ति तत्ते पदं परं संग्रहीण
वृक्षैः सर्वाद्वाराणि संसम्यहं मनोहृदि निरुच मूर्ध्याधानात्मन प्राणामसिस्तो योगधारणः ओमि तेकाक्षरं ब्रह्म व्याहरं मनुस्मरणं यः प्रयाति त्यजन्तदेहं स याति परमां गति अन्यन्यचेता सतं यो मां संस्थिता तस्यां सुलभं प्रार्थनियुक्तं तस्य योगिनः ममुपेत्य पुनर्जन्म दुःखा लयमासं सत्वता प्रापदुशोषितमस्वारं सुदं परमां गतिः आब्रह्म बबुलालोकः पुनरावर्तिनोऽर्जुनः मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यन्त महर्य ब्रह्मणो विदुः रात्रियुग सहस्रार्ध सहस्रान्तां ये ते होरात्र विदो जनाः अव्यक्तस्य सर्वा प्रभवत्यन्तः रागन्धिः रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंयते भूतग्राम स एवायं भूत्वा प्रलीयते रात्र्यागमे वश पार्थ प्रभवत्य रामभिः प्रदस्त्य बान्धुभावुन्यो भक्तो भजवदात्मनः यश सर्वेषु भूतेषु नश्यन्तु न विशंसति व्यक्तोऽक्षरः त्यक्तोऽक्षरः माहु परां गतिं यमं प्राप्य न निर्वन्ते तद्वातादं परं मम पुरुषः स परमं प्रार्थ प्रवक्त्वा लभ्यसन्नेयः यशान्तं स्थानि भूतानि येन सर्वामिदं ततहं यत्र काले तनावृत्ति मावृत्ति चैव योगिन यत प्रयाता यान्ति ते कालं वक्ष्यामि वर्तवर्षः अग्निर्त्योरितः शुक्लः श्रीमासा उत्तरायणः तत्र प्रयात गच्छन्ति ब्रह्मविदो जनाः धूम्रोधर कृष्ण प्रणश्च सन्धितः तत्र गत्रम संयोते योगी प्रप्य निवर्ततः शुक्ल कृष्णेन गतिं ब्रह्मे जगतः शाश्वती मतिम् एकया याते नावृत्ति मन्यवार्तते पुनः नेते स्थिति पार्थं जने योगी गुह्यते कञ्चन तस्मात् सर्वेषु कालेन योगयुक्तो भवार्तुतः देवेषु यज्ञेषु तपस्सु चैव दानेषु तादृश तत्पुल्यफलं प्रदिष्टं यत्तेति तत्सर्वमिदं विदित्वां योगी परं स्थानमुपेति चातित बोलिए अष्टमोध्याय समापन। बोलिए श्रीमद्भगवत गीता मैया की जय। अथ नवमोऽध्याय श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्य न सूयते ज्ञानं विज्ञान संहिति संज्ञात्वा मोक्षसे सुवात राजविद्या राजगुह्यं पावित्रमिदं पुरुषं प्रत्यक्षावगं धर्म्य सुबुद्धं कर्तुमपयतः आश्रददानः पुरुषा धर्मस्य तत्परः परन्तपः अव्यक्तं मां निवर्तन्ते मृत्यु संसारवर्तन मया ततमिदं सर्वत जगद्विजयमूर्तिमानः मस्यानि सर्वभूतानि न चाहं ते स्वपसुतः न च मस्यानि भूतानि पश्यमे योगमेश्वमेश्वर भूतभृन्न च भूतभूतस्थो ममात्मा भूतभावन यथाकाशंसतो नित्यं वायु सर्वमहान तथा सर्वाणि भूतानि मत्स्यानि परापराधनः सर्वभूतानि कौन्तेय प्रकृति यान्ति मानः कल्पक्षये पुरांस्तानि कल्पादो विसर्जितः प्रकृति स्वमावृष्यश विसृजामि पुनः भूतग्राम विकृतस्न वशं प्रकृति स्ववर्षतः न च मां तानि कर्माणि निवर्ण ग्रन्थि धन संजय उदासीन वसादीन सीन समवसक्ता तेषु कर्मसु मयाध्यक्षेण प्रकृतिं सूयसे सचराचरः हेतुनानेन कौन्तेय जगदीश्वर परापरे आवायजानन्ते मां मूढा मानुषीः तमुनाश्रितः परं भवति जानन्तो मम भूत महेश्वरः घोषां मोघासा मोघ कर्माणो मोघ ज्ञान विचेतसः राक्षसी मासुरी चैव प्रकृति मोहिनी श्रियः मम महात्मात्मनः मां पार्थदेव प्रकृतिमाश्रितः भजन्तः नन्यमनसो ज्ञात्वा भूतादिम भव्यतः सततं कीर्तयन्तन्तो मां यतन्त्र दृढवावृतः नमस्यन्त्यश्च मां मत्वा निक्तो त्वां
उपासते ज्ञानयज्ञेन चाप्यञ्जीयते ययन्तो मापुपासते एकैत्वेन कृष्णेन बहुधा विश्वतो मुखः अहं क्रतुरहं कृजज्ञ यज्ञ स्वदाहमवपो मोपदस्नः मन्त्रोऽहं वैवाज्यमहमग्निरहं हुतहं पितामहस्य जगतो माता दाता पितामहं वेद्य प्रवीरतो ओंकार ऋषिमास यजुर्देव च अनन्यासिमां ये जना प्रत्युपासते ये तेषां नित्यायुक्तानां योगक्षेमं महाम्यहं ये येऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वका अहं हि सर्वज्ञानानां प्रोक्ता च प्रभुदेव च न तु मामभिजानन्ति तत्त्वेनादजिवन्ति ते यान्ति देवव्रता देवान् त्रिण्यान्ति पृथिवीव्रता भूतानि यान्ति भूतेज्याः यान्ति मय्यमध्या येनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या प्रयतमस्नामि प्रयतात्मनः यत्करोषि यदाक्ष्यामि यदुषोषि तदासि यतः यदपश्यामि कौन्तेय तत्कुरुष्वं मदर्पणम् शुभाशुभफलैव भोक्ष्यैष कर्मबन्धने योऽसरश्च विदुर्यशोच तामुपेय संशयः समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्वा मयि तेषु चाप्यहम् अपि तेषु दुराचारो भजते मामन्यः भागः साधुरेव सन्तव्य सव्यहतोषि ततः श्रीसतः विप्रं भवन्ति धर्माणां संस्मृतिनिषञ्जति कान्तेः प्रतिजाजनीयं न मे भक्ताः प्रवसति माहि पार्थं समाहितं हे विश्व पापयोनिजः स्त्रियो वेश्यास्तः शूद्रापि यान्ति परां गतिः किं पुनर्ब्रह्माणा पुण्या भक्त्या राजसस्तः निर्जमुखं लोकमिमं प्राप्य भजस्व मद्भक्तो भञ्जाति मां न स्वीकृतः मामि युक्तेव आत्मानमात्मार्थे नवमोऽध्याय समापन। भगवद्गीता मैया की जय। अथ दशमोऽध्याय श्री भगवान् उवाच भूय एव महाभाग शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितवाम्यहं माम्यं न मे विदुषुरगताः अवश्यं न महर्षयः अहमादिः देवानां महर्षिणः महिषीणां च सर्वदा यो मामजनादि च वेत्ति लोकमहेश्वरः संव्योमवत्यैव सर्वाणि पापे मुच्यते बुद्धिज्ञानसमं मोदं क्षमां सत्यं दमः समं सुखं दुःखं बभो भावो भयं चावभयं च हिंसा सहिंसा समतां दृष्टितपोदानं यशोदयशः भवन्ति भवं भूतानां मत्त एव ब्रह्मर्षि सप्तं पूर्वे चात्वारो मनवस्ततः मद्भावा मनसा जाता येषां लोक इमां प्रजाः येषां भूति योगं च एवं भूवित्ति तत्त्वतः योगिकम्पेन योगेन सृजते नाथ संशय अहं सर्वस्य भूमत्तं सर्व प्रवर्तते इति मत्वा भजन्ते मां बुद्ध्वा भव समन्विता मञ्जन्ता मद्प्राणाः बोधयन्ति परस्परम् अथ कन्दर्शां नित्यं तुष्टयन्ति रमन्ति च तेषां सतयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं ते योगं त येन मापुपस्थिते तेषामेवानुकम्पार्थ महमज्ञान्यं तमः नाशम्यवदो ज्ञानदीपे वस्पतिः अर्जुनवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्य मादिदेव बाहुरुषं सर्वे देवर्षियो नारददास संस्था असतो देवलोके व्यास स्वयं चैव भविष्यते सर्वभूतमन्ये यन्मां देवसि केशव नहि ते विपुर्देव दानवः स्वमेवात्मात्मानं वेत्यं तं पुरुषोत्तमं भूतभावन भूतेश देवदेव जगत्पते मुक्तधर्मस्य शेषस्य दिव्य भूतः यान्मे भूतानि लोकानि मातृव्याप्ति स्थितः कथं विद्यामहं योगी सदा सया पीडितन्त्यः तेषु तेषां भावे च नित्योऽसि भवन्ति विधा योगं
विभुजे च जनार्दनं युधं भूय कथं तृप्तिः षड्वतो नासि मे मृतम् अर्जुन श्री भगवान् वाच हन्तं ते कथमश्यामि दिव्या यान्ति विभूतयः प्रधान्यतः कुरु श्रेष्ठ हन्तन्त्यो विस्तरस्मि मे अहमात्मा कुरु गुणाकेशः सर्वभूतानि स्थितः अहमादृश्य मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविंसुमानहं मरीचिर्मरुतास्मि नक्षत्राणामहं सतिः वेदानां सामवेदोऽस्मि देवानामपि वासुनः इन्द्रियाणां मनश्चामि भूतानास्मि चेतनः रुद्राणां सङ्गरश्नासि चेतिश्चोदक्ष संसदः वसूनां पावकं स्नानं मेरुं शिखरिमार्जितः पुरुषो मुख्यं मां विद्धि पार्थ बृहस्पति सेनानि स्कन्द संसामस्मि सागरः महर्षीणां भृगुरहं निरास्मि कञ्च यज्ञानां शपयज्ञोऽस्मि स्थावराणां हिमाचलः स्थासन् सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वासि त्रयस्य सिद्धानां कपिलो मनु उच्चै सर्वसमस्वान् विद्धि माममृतोद्भव ऐरावत गजेन्द्राणां नारायण च नराधिपः आथा आयुधानामतं वज्रं धेनुं नासिकमादृतं प्रज नश्मामि कन्दर्पं सर्वार्थस्मि वसुकः अनन्तस्मास्मि नागानां वरडो यादशास्मः पितॄणा मर्यास्मा चास्मि संयमः संयमतात्मनः प्रहन्दशास्मि दैत्यानां कलतात्महं मृगाणां च मृगेन्दोऽहं वेणतेश्च पक्षिणहं पवनः पवतास्मि श्रीरामः शस्त्र भूतात्मनः यथाणां मकरश्यामि स्तुरसदामवधिशाज्जान्मधिः सग्राणामन्ति रक्षन्ति मध्यं चैवामरुद आद्यमविद्या विद्यानं बाध प्रबदात्मनः अक्षराणा मकारुष्मि तद्वसाकाभिषजः अहमेवास्य कालो दाताहं विश्वतोमुखः मृत्यु सर्वहरश्चाभियो भवितश्चते कीर्ति श्रीवाच श्रीवाच नीरिकासमस्मृतौ मेदमे स्त्रितवचः क्षमा बृहस्माकं तथास्मानं गायत्री छन्दसामपः समामाशानां मार्गशीर्षोमहमृतूनां कुसुमाकर दृढं छलमासत्यं तेजस्तेजनस्मृतहं जनोऽस्मि व्यवशासोऽस्मि सत्त्वं विशोधितः विश्रीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनां व्यासः कवीनां सुनान् कविः दण्डो दमयतानस्मि निधिदस्मि निधिदस्यो मौनं गुह्यानां ज्ञानं ज्ञानवतामहम् अचापि सर्वभूतानां बीजं तदर्जुनं न विनाजास्य भूतं सदा ऋतं न चान्तो नान्तोऽस्मि मम देव्यानां विभूतीनां परन्तरभम् एष यदि तु दे शतः प्रोक्ता भूतेर्विदुंसो ततः यद्विभूते सत्त्वं श्रीमधुर्चित तमेव वा तदा देवा वदस्त्वं मम तेजो समम्भसः अथवा बहु नेतेन किं ज्ञातेन तवार्जुनः वृष्टभ्याहमिदं कृष्णमेकासेन स्थितो जगतः। 10वाध्याय समापन। बोलिए श्रीमद्भगवत गीता मैया की जय। अथेकादशमोऽध्याय। अर्जुनवाच मदनुग्रहाय परमं गुह्य मध्यात्म संजितः यत्त्वयोक्तं वचस्तेन मोहोऽयं च विगतो मम भवाम्ययि भूतानां श्रुतो विश्वतो मनः सत्त्वत्तः कमलपत्राक्ष महात्म्यमपि चाव्यतम् एवमेतद्यथा आत्मानं परमेश्वरः द्रष्टुमिच्छामि ते पुरुषं रूपमेश्वरं पुरुषात्मः मन्यसे यदि सत्त्वस्य मया दृष्टमिति प्रभो योगेश्वरः ततोऽमि त्वं दर्शयात्मानमव्यतः। श्रीभगवानुवाच पश्य मे पार्श्वरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि च शूद्रा न विष्णु मरुतस्ततः बाहुन्यष्ट पूर्वाणि पश्यताश्चर्याणि भारतः कस्तं सागरश्च प्रशयाद्य सचराचरं मम देहि गुणाकेश यच्छा न्यदुमिच्छामि न तु मां शक्यसे दुष्ट मयि नैव स्वचुषा दिव्यं ददामि ते चक्षु
पश्यमे योगमे संजय उवाच एवमुक्ता ततो राजन् महायोगीश्वरो हरितंसद दर्शयामास पार्थाय परमं रूपमेश्वरः अनेकसहस्रनेकाद्भुत दर्शनः अनेका दिव्याभरणं दिव्यानेकूथ ध्यतायुधं दिव्यामाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वास्य मयं देवमन्तरं विश्वतो मुखम् देवी सूर्यसहस्रस्य बहु भवेदुगदिसितं यदि भायदृशा स्याद्भावस्य महात्मनः तत्रेकांशस्य जगचिद्य प्रभि भक्तमणिकथाः अपश्य देवस्य शरीरतः पाण्डवास्तताः ततः स विस्मयाविष्टो हृदयष्टोष्टाधन्यः प्रणम्य शिरसा देवं कृताञ्जलिपरायत अर्जुनवाच पश्यामि देवासतः देवं देहे सर्वास्ततः भूतः विशेषज्ञान ब्रह्माणामीशम् कमला सनस्तः ऋषिणं सर्वानुरंगाश्च दिव्यानः अनेक सहस्र अनेक बाहुरद वक्तृनेनः पश्यामि तं सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुरुषतवादितः पश्यामि विश्वे स्वरं विश्वरूपं विकीर्तिन गदिनं च क्रीडं च तेजो राशि सर्वतो दीप्तिमन्तरः पश्यामि त्वां निर्दोषं समन्ता दीप्ता नलार्कद्युतिमप्रमेयम् तमक्षरं परमं वेदितव्यं तमक्षं विश्वं परं निधानयं तमभ्यं शाश्वतं धर्मगुप्तः सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तवन्तवीर्यम् अनन्तबाहु शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिवीयोजनं हि व्याप्तं त्वेकेन विशन्ति सर्वा दृष्ट्वा दुतं पुरुषं त्वमेकं लोकत्रये विवसित महात्मनेन अमिहि त्वां सुरसष्टा विशन्ति केचिद्वितां पश्यलीलयो शृण्वन्ति स्मरन्ति त्वां महर्षि स्वां शङ्काः स्तुवन्ति पुष्पलाभिः रुद्रादित्या सर्वसु ये च साध्य विश्वेश्विनो मरुतास्यो स्म पाश्चः गन्धर्वक्षया शुद्धशङ्का विशन्ति त्वां स्मृतिं चैव च सर्वे रूपमहं ते बहुभक्तेन नेत्रेयं महाबाहु बहुबाहुरूपादादमः बाहुधरं बहुधनष्टा करालं दृष्ट्वा लोकं प्रव्यदितास्तताहं नभं स्फुरदं दीप्तमणिकवर्णं व्यात्ताननं दीप्त विशालनेत्रं दृष्ट्वा हि त्वां प्रव्यतितातुरात्मा दृष्टिः विदामि शमं च विष्णो दृष्ट्वा करालीं मुखानि दृष्टिव काला नल सन्निभानि दिशो न जाने न लवे च दर्शन सर्व प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रपुत्रा सर्वे शैवा नेपाल संगे भीष्मो द्रोढ सुधापुत्र सतासुः शास्मदीये रपियोदमुख्ये वस्त्राणि चेत्वरममाणा विशन्ति दृष्टा करालानि भयानकारिणी केचिद्विलग्ना दशनान्तरे च सन्दर्शते चूडे तेरुतमाङ्गे यथा नदीनां बहवो वेगाः समुद्र मेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा द्विषन्ति वक्त्राण विभञ्जलिं च यथा प्रसीदं ज्वलन्तं पदङ्गा विशन्ति पाषाणं समिद्धवेदः तथैव नाशं विशन्ति लोका तथा विरक्ति वक्त्राणि समिर्वेगाः हेलिहासे स्रगजासं समन्ता लोकशामविदं तेजोभिरा पूरजगत्संग्रहं भाषन्तव्युग्रा प्रतपन्ति विष्णु आख्याहि मे को भवानुग्रहरूपो नमोऽस्तु ते देववरं प्रसीद भिक्षामि भवन्तमाद्यं न हि प्रजानां तव प्रविष्टं श्रीभगवानुवाच कालोऽस्मि लोकभयं कृतविद्यो लोकास्मि कर्तु मया प्रवर्तय ऋतेऽपि त्वां न भविष्यन्ति सर्वे यो वश्यस्थिताः प्रत्यनिकेषु योधा तस्मात्मुष्टिमुत्तिष्ठ यशो लभतः जित्वा शत्रून्वभुक्षस्व राज्या समृद्धम् यत्रैवेते नियता पूर्वसं निमित्तमात्रं भवशेषान्नं द्रोणं च भीष्म च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हृतास्त्वं जयिमा व्यतिष्ठिता युद्धस्तु तेजासि रणे सपत्नाम्
संजय उवाच एतच्युता वचनं केशवस्य कृताञ्जलिवेपनामं कीर्तिः नमस्कृत्वा भूय एवाह कृष्ण सद्गतं भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश प्रकृत्यो जगदयोजितं च रक्षांसि भूतानि ऋषो द्रविडं सर्वे नमस्यञ्च सत्संज्ञा कस्माच्च तेन नरेन्महादृतं नरीयसे ब्रह्मणोऽप्यादिकत्रेण अनन्तं देवी स जगति नावासुधः त्वमक्षरं सदा सततपरं यत्र तमादिदेव पुरुषं पुराणहं स्वमस्य विश्वस्य परमं विधानं वितासि वेद्यं न परं च वदाम त्वया ततं विश्वमतद्रूपं वायुर्मथोऽग्नि वरुण शशाङ्क प्रजापतिश्च प्रतितात्मवञ्ज नमो नमस्तेस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरुषास्तु पृष्ठदस्ते नमोऽस्तु ते सर्वतः एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वमवाप्नोति ततोऽसि सर्वः सखेति मत्वा ससभं यदुक्तं के हे कृष्ण हे यादव हे सखेति आजानता महिमान सदैव मया तमादात् प्रणेन वापिः तच्चावहात् समकृतोषिः विहारसस्यानसना भोजनेषु एकोऽथवाप्यच्युतः तच्छामहि त्वामहम प्रमेयं पितासि लोकस्य शारदस्य त्वमश्च पुनश्च गुरुर्गरीर्ष्याय नत्वा कृतोऽन्यः लोकात्रयेऽप्य प्रतिमप्रभास्यः तस्मात् प्रवणम्य परिधाय कायं प्रसादये त्वाममीशमीड्य प्रतिपदे पुत्रश्च सखेयं यशुप्रियं प्रियायार्देवं सोढुम् आदृष्टा पूर्वं ऋषितोऽस्मि दृढायि बहिनं च प्रवियदितं मनो मे दतेदं मे दर्शनं देवरूपं प्रसीद देवेश जगन्निवास कीर्तिन गतं चक्रस्य मृच्छामि त्वां द्रष्टुमर्हति तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो वयं विश्वमूर्तेः श्रीभगवान् उवाच मया प्रसन्नमिदे तव रूपं परं दर्शितमात्मयोगा तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन दृष्टपूर्वं न वेद यज्ञाद्वयनेदानेन न च क्रियाभिर्न तपो विरुग्रेव रूपं सख्यमहं त्रिलोके दृष्टं त्वदन्येन कुरु प्रवीड माते मापेभ्यता मा च विमूढभावो दृष्ट्वा रूपं घोरमेढमपेतः व्यपेतमे प्रियतमना विनष्ट्वां तदेव मे रूपमिदं प्रपश्य श्रीसंजय उवाच इत्यर्जुनं वासुदेव सतोत्तरुक्ता सुक्तं रूपं दर्शयामास भूय साश्वासयामास च भीत वेनं तद्भूत्वा पुनः सौम्यमुपपूर्वमात्मा अर्जुनवाच दृष्टविद्यमानुषं रूपं तव सौम्यं जनार्दनम् इदानीमस्मिन् संवृत्ता सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदूर्स समिदं रूपं दृष्ट्वा वानसि यन्मनं देवायाप्यश रूपश्च नित्यं दर्शनकाङ्क्षितः नाहं वेदेन तपसा न दानेन च चेज्यतः सख्यम् एव विदो दृष्टं दृष्टवानसि मां गता यतः सत्याजीवजयक्त्या सत्यमिविथोऽर्जुनं जातु दृष्ट्वा च तत्त्वेन प्रविष्टेन च परस्परं मत्कर्म भवत्या सङ्गवर्जित निवेरः सर्वभूतेषु यः स मामेति पाण्डव। एकादशोऽध्याय समापन। बोलिए श्रीमद्भगवत गीता मैया की जय। अथ द्वादशोऽध्याय अर्जुन उवाच एवं सदयुक्ता ये भक्तास्तं परिपासते ये चाक्षरमभक्ता तेषां ते योगवित्तमहं। श्रीभगवानुवाच मय्यावेश मनो ये त्वां निरक्तयुक्तापासाप्न उपासते श्रद्धया परयोते पितास्ते मे युक्ता मताः ते ये त्वक्षर
मरिनिदेश्च व्यक्तः परशुया पासते सर्वत्र गमश्यञ्च च कूटमसिद्धः ध्रुवं सन्निध्यमेन्द्रियग्रामं सर्वत्र समुद्वते ये प्राप्नुवन्ति वामेन मामेवः सर्वभूता भूत इति रताः क्लेशो इतरतेस्तु सामव्यकान्तासक्तचेतसः मव्यक्ता हि गतेतुर्दुःखं देहवद्भिरवाप्यसेः हेतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अन्येषु योगिन मां ध्यायन्त उपासने तेषां मम समुद्रत्या मृत्युरासन् संसारद भवामि निरक्तश्चाच मय्या वेशेति मय्येव मनः साध्वस्त मयि बुद्धि निवेशयः निवसिष्यति मय्येव अत ऊर्ध्वं च संशयः अथ चित्तं समाधातु सकृति मयि स्थितः सभ्या अभ्यासयोगेन ततो मक्षिमप्सुः धनञ्जय अभ्यासे शम्यन्तु सत्कर्म परो भवत मदर्थमपि कर्मणि कुर्वन् सिद्धिभवास्तिः अथेत सन्ततयुक्तोऽसि कर्तुमध्योगमाश्रितः सर्वकर्म फलत्यागं तथा कुरु यतात्मवानः श्रेयो हि ज्ञानमभ्यासं ज्ञानाद्याविशिंसते ध्यानात् कर्म फलत्यागस्त्यागाच्छातिरन्तरः अद्वेष्टा सर्वभूतानां मैत्र कारणम् एव च निर्ममो निरंकार समदुःख सुखं शमिः सन्तुष्टः सततिं योगी यतात्मा दृढनिश्चयः मय्यर्थी तमनोर्बुद्धियो बदमर्थ समे प्रियः यस्मान्त्रो द्विजते लोको लोकात्रो द्विजते च यः हर्षामर्षमुक्तो यः स च मे प्रियः अनपेक्ष शुचिदक्षः उदासीनो गतव्यतः सर्वारम्भ निरक्षोष यो य समे प्रियः यो य हन्तस्य न युजस्य यो योचते कांक्षणः शुभ परित्यागी भक्तिमान्य समे प्रियः समशत्रुन् च मित्रे च तथा माना प्रमानगो नयुः शीतोष सुखद शिष्ट समां संग विवर्जितः तुल्यनिन्दास्तुतिर्मौनिः सन्तुष्टो येन किञ्चनः अनिकेतः स्थिरमतिर्विभक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तः प्रतिपासते श्रद्धाना मत्परमा भक्तास्ते तीव मे प्रियाः द्वादशोऽध्याय समापन बोलिए भगवत गीता मैया की जय। सोम अथ त्रयोदशोऽध्याय श्री भगवान वाच एदं शरीरं कौन्तेय छत्रमित्य विधीयते यद् एतद्योविति तं प्राहुः क्षेत्रज्ञ इति तद्विदितं क्षेत्रज्ञ चापि महाविद्धि धर्मक्षेत्रेषु भारत क्षेत्रज्ञयोर्तनार्थाय ते अज्ञानमतं वमः तत्रेकं जिज्ञासाद्विष तद्विकारणं तच्चयतः सचयो तत्प्रमावावशिष्य तत्प्रणयेन शृणुः ऋषिर्बभूदः गीतं छन्दोभिवृद्धि पृथकः ब्रह्मसूत्र पदेश्चैव अन्तु मध्वीर्निश्चते महाभूतान्यहुंकारो भूम बुद्धिरव्यक्तमेव च इन्द्रियाणि दशेकं चं पञ्चचेन्द्रियौचरः इन्द्रियाद्वेषः सुखं दुःखं संगास्तेजो धृतिः तेजस्य समाधिश्च सविकाराः समुद्भवैः कामादिहिंसा शान्तिराजस्व आचार्योपासनं शोधम् विग्रह इंद्रियार्थेषु विराग्य मनहंकार एव च जन्म मृत्यु जरा व्याधि दुःख दर्शनम् आसक्तिरनभिक्तष्टंगं पुत्रदार गृहादिषु नित्यं च समचित्तत्वमिष्टा निष्ठोपमष्टितः नयि चानन्य योगिन भक्तिरव्यविचारिणः विविक्त देश सेवित्वा मरतीर्जन संसदिः अध्यात्म ज्ञान विन्द्यस्य स्वतत्व ज्ञानार्थ दर्शनम् एतज्ज्ञानमिदं प्रोक्तः मज्ञानं तद्व तो जनाः ज्ञेयं तद्व प्रवक्ष्यामि यज्ञा त्वामृतसंयुते नादिमतुलं ब्रह्म न सत्त्वनादुच्यते सर्वतः प्रणिपादं तत्स्मृतोदिषु मुखं सर्वतः श्रुति मलोके सर्वमात्म तिष्ठति सर्वेन्द्रिय उडावाश सर्वेन्द्रिय विवर्जितं
असक्तं सर्वभूचैव निर्गुणां गुणभुक्तचाह बहु बहिरन्तश्च भूताञ्च भूतानामचरं चरमिव च सूक्ष्मत्वादेशश्च दुर्दं चान्तिकर्म च ततः अभिव्यक्तं च भूतेषु व्यक्तसंनिहितस्तरं भूतवर्ति च यज्ञेयं सहस्रीपविश्य च ज्योतिषामपि यज्ञोति स्मृत्य परमुच्यते ज्ञानं यज्ञे समाधि च हृदि सर्वस्य वितिष्ठतः इति क्षेत्रं तथा ज्ञानं क्षेयं चोक्तं समामतः योद्भक्त एतद्विज्ञाय मद्भवायो पपद्यते पुरुषं चैव विद्यनादि भवापि विकाराश्च गुणाश्चैव विद्धि प्रकृति संभवान् कार्यकरण कर्तुश्चैव हेतु प्रकृति च रुच्यते पुरुषः सुख सखारं भोक्तो हेतु रुच्यते पुरुषः प्रकृतिस्ततो हि मुक्ते युतं कारणं गुरुसङ्गुष्यः सदस्योर्निजतलम् उपद्रष्टानुभक्तानां च भक्ता युक्ता भोक्ता महेश्वर परमात्मेवि चाभ्युक्तो देहेऽस्मिन् पुरुषः परः न एव वेति पुरुषः प्रकृतिश्च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो विजायते धन्यानि नामपि पश्यान्ति अन्ये चाकिनि योगेन कर्मणि योगेन चापरेः अन्ये त्वैव मत्स्याजन्तं श्रुत्वा निवेव प्रदासते तेऽपि चाते रन्तेव मृत्युश्रुते परायणाः यावञ्जाते किञ्चन सत्त्वं स्थावरं जङ्गमं क्षेत्रज्ञ संयोगासद्विद्वितः भर्तर्षवः समं सर्वेषु भूतेषु तिष्ठन्तः परमेश्वरम् विनश्यन्तं यः पश्यति न स पश्यति समं पश्यन्नि सर्वत्र समविस्ततिमीश्वरहं स हिनस्त्य त्वमात्मानं ततो याति परां गतिः प्रकृतिव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानं स पश्यमि यदा भूत पृथग्भावमेकस्तमनुपश्यामि तत इव च विस्तारं ब्रह्म सम्मध्यते तदाह अनादि सत्त्वा निर्गुणात्वा परमा योनिता शरीरस्थोऽपि कौन्तेय न करोति न लिख्यते यथा सर्वगतः सूक्ष्म ताकालोपपतिते सर्वत्र देहे तथात्मानोपलिप्यते यदा प्रकाशते कृष्णालोकमिमं रविः श्रोतव्यं क्षेत्रं तथा कृष्णं प्रकाशति भारतः क्षेत्रज्ञयोरेव अन्तरं ज्ञानवक्षुषः भूत प्रकृति मोक्षं च ये विदुरान्ति ते परम। त्रयोदशोऽध्याय समापन। बोलिए भगवत गीता मैया की जय। अतः चतुर्दशोऽध्याय। ओम श्री भगवान वाच परमं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्जात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपसृत्य मम साधुर्यमतां गतिं सर्वेऽपि नोपजायन्ते पलयन्ते न वदन्ति चाह। मम योनिब्रह्मा च ब्रह्मा तस्मिन् गर्भः तथाम्यहं समं सर्वभूतानां ततो भवति भारतः। सर्वयोनिषु कौन्तेय भूतसम्भवीयाः सा तासां ब्रह्मयोनिरं बीजप्रदः पितः। शतं रजस्तमिमे गुणाः प्रकृतिश्च सम्भवः निबध्यन्ति महाबाहो देहि नवव्यतः तत्र सत्त्वं निर्मलभ्या लत्वा प्रकाशममामनामयं सुरसङ्खे सङ्गेन बध्नाति शानसिंहेन शानभं रजो राजा रजो रागात्मकं बुद्धि विद्धि कृष्णासङ्गमस्मृतः सन्निधत्याति कौन्तेय कर्मसङ्गेन देहिना समस्त्वज्ञानजनं बुद्धि मोहनं सर्वदेहिनां प्रमादलस्या निद्राज विश्वनिबन्धनं भारत सतं सुखे प्रसञ्जामि रज कर्माणि भारत मनस्यायुधं तन्मं प्रमादे यत्सुतः रजस्तमश्चामि भूयश्च सर्वभवति भारतः रजसत्वं तमश्चैव तमः सत्वं रजस्ततः। सर्वद्वारेषु देहेऽस्मिन् प्रकाशः उपजायते ज्ञानं यदा यदा विद्यावृद्धिं सत्त्वमिदविद्धः लोभ प्रवृत्तिदा मम्भः कर्मणा समस्मृतः कसम्य रजश्चेतानि जायन्ते स्मृते भारते अप्रकाशो विवृतश्च प्रमादो मोह एव च अपश्यन्ते जायन्ते विवृद्धे कुरुनन्दने यदा जत्वेन वृद्धे तु प्लयन्ते याति देहभूता ततो मविदहं लोकान् मां प्रवृत्यते रजा
विनाशी प्रलयं गत्वा समृद्धसंगि युजायते ता प्रलीयस्मन्ये मूढयोनियुजायते कर्मणः स्वीकृतस्याहु सात्विकं निर्मलं फलं स्वफलं दुःख अज्ञानं तमसः फलहं सत्त्वामज्वादयते ज्ञानं रजसो लाभो लोभः एव च प्रमादमोहः तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति तत्त्वस्था मध्ये तिष्ठति राजसः जगन्यः गुणविस्तश्च अथो गच्छति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्ट्वा न पश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सुतिष्ठति गुणानेतानतीन्द्रिय तृतीयः देहसमुद्भवं जन्म मृत्यु जरा दुःखे भुक्तो मृतसममसुच्यते अर्जुनवाच केलिङ्गे स्त्रीगुणानेकातानीन्द्रो भवति प्रभुः किमाचार कथं चेता श्रीगुणानति वर्तते श्री भगवानुवाच प्रकाशं च प्रवृत्तं च महामोहमेव च पाण्डवं न द्वेष्टि प्रमवृतानि च प्रवृत्तानि काञ्चिता उदासीनो गुणैर्यो न विलाज्यते गुणा वर्तन्ते इत्यन्ते यो भवते तेङ्गवे समुद्वद सुखं त्वष्टां समलोका तव सम्मदयत तुल्य प्रिया प्रियो क्षीरा तुल्य निन्दात्मसंसुतिः मानामनवशोज तुल्यो मिना मित्रार्विष्यते सर्वार्च गुणातीत स उच्यते मां च यो मां यो भक्तियोगे सेवते भक्तियोगे च सेवते स गुणस्थित्या कल्पते ब्रह्मणोऽपि प्रतिष्ठात्मा च शाश्वतः च धर्मस्य सुखस्यैकान्तिकस्य च चतुर्दशोऽध्याय समापन। बोलिए भगवत गीता मैया की जय। अथ पंचदशोऽध्याय श्री भगवान वाच ऊर्ध्वं मूलमधः शाख। ओम पञ्चदशोऽध्याय श्री भगवान वाच ऊर्ध्वमूलमधः शाखमस्वत्थं प्रावृभ्यं छन्दांसि पर्णानि यस्तं वेद स वेद वेदश्चोदमधस्तास्तस्य शाखा गुणप्रभदा विषयप्रबाला अरश्च मूलानि सुन्तानि कर्मानुबन्धीनि मनुष्यलोकेन रूपमस्येह मदतोपलभ्यते नान्तो न चादन्न सम्प्रतिष्ठा अश्वत्थमेनं शिवरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तदा पदं तत्परिवारगतव्यम् यस्मिन् गतान् न वर्तन्ते भूय तमेव चाद्यं पुरुषं प्रपद्ये तत्प्रवृत्तिं प्रसिता पुराणी निर्माणमोहासङ्गदोषाध्यात्मनित्या निवृत्तिकामाद्यै मुक्ता सुखदुःखसञ्जये गच्छन्ति मूढापदमप्येतत् न पावते सूर्यो न शाङ्को न पावक यदूतनवन्त धाम परमममसु जीवलोके जीवभूत सनातन वनसृष्टानीन्द्राणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चायुत्क्रामति ईश्वरः गृहीत्वैतानि संयाति वायुगन्धान् निवासयात् श्रोत्रं चतुष्पदं च श्रमघ्राणमेव च अधिष्ठानमधिष्ठायं विषयानुपसीवते उपक्रामन्तं स्थितिं वापि भुञ्जानं वा गुणान्वितं विगुणादापविशन्ति पश्यन्ति ज्ञानचक्षुषा ततो ज्ञानश्चैव पश्यन्त्यामद्य मन्यवस्थितम् अदन्तोऽव्यकृतात्मानो नैव पश्यन्ति चेत् सदाधिगत्य यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्रो तत्तेजो विद्धिमामकं गामाविश्य च भूतानि धारयाम्यं मोजसा पुष्पाणि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमासदा प्राणापानसमायुक्तः पचाम्यं चतुर्विधं तमस्य चाहमृतसन्निविष्टो मदस्मृतिज्ञानं पोहनं च वेदस्य सर्वैरहमिवित्यो वेदान्तिकृतदेव चाहं द्वारपूर्वसो लोके च अक्षर एव च सर्वाणि भूतानि कुटुच्छाचर उच्यते उत्तमः पुरुषः स्वस्य परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य भवत्यव्य ईश्वर यथाक्षरमिदमतीतोऽहं मच्छरादपि चोत्तमः सोऽस्मि लोके वेदो न प्रतितः पुरुषोत्तमः यो मावेशमं पुरुषं मूढो जानाति पुरुषोत्तमः स सर्वविद भजति मां सर्वभावी न भारत इति गुह्यतं शास्त्रमिति युक्तं या नघ एतदुद्ध्वा बुद्धिमान् न्यासकृतकृतश्च भारतः। ओम तत्श्रीमद्भगवद्गीतायां संवादे पुरुषोत्तम योगी नाम पंचदशोऽध्यायः। बोले श्री भगवद गीता मैया की जय। षोडशोऽध्यायः श्री भगवानुवाच भयं सत्त्वशुद्धि ज्ञान योग्य व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपवार्जनम् अहिंसा सत्यमक्रोधः त्याग शान्तिरपैशुनम् दया भूतोश्च लोकलोलुप्त्वं मार्दवः हि चापलम् तेज क्षमा धृतिः शौच मद्रोहो नातिमानिता भवन्ति सम्पदं देवीमभिजातस्य भारतः
दम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चापजातस्य पार्थसम्मतमनुश्रीं देवी भद्रमोक्षाय निबन्धाय सुरीमता मासुता सम्पदं देवीं जातु पाण्डवः भूत सर्गो देवो निस्मे देवासुर एव च देवो सरस्प्रोक्तं वासुरं पार्थमेश्वरणिः प्रवृत्तिं च निवृत्तिं च जनानो विदुरासुराः न शोचं नापचाचारो न सत्यं ते सुविद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्य कामहेतुकम् एतादृष्टमवशिष्ट नष्टात्मानो न बुद्धया भगवत्या कर्माणचयाय जगतो हिता काममासत्य दुष्पूरं दम्भमानवनान्विता निरुद्धकृत्वा ग्राह्यान् प्रवर्तन्ते शुचिव्रताः चिन्तामप्रयो मेताय प्लायमुपासता कामो भोगपरमायिता वदति निश्चिताः आशापासतैः बद्धा कामक्रोधपरायणा निहन्ति कामभोगार्थमन्येनार्थसञ्चयाम् इदमत्यमया लब्धमिमं प्राप्स्ये मनोरथाम् अदमस्ति इदमं हृदि मे भविष्यन्ति पुनर्धनाम् असो मया तस्य शत्रुहन्यस्ये चापरान्नपिः उश्रोमहमं भोगी सिद्धोऽहं बलवान् सुने सुखी आड्योपजान्मस्ति किन्नो सततो मया इच्छेदास्यामि योनिन्मोदित इत्तिज्ञानविमोहितानि एकचित्तविभ्रान्ता मोहजाल समावृता प्रसक्ता कामभागेषु पतन्ति नरकेषु चौ आत्मसम्भाविता श्रद्धा धनमानमदान्विता यजन्ते नाम यस्तैषे गिद्धा दम्भेनाविधपूर्वकाम् अहङ्कारबलं दर्पं कामं क्रोधं संसृता महात्मा पर्वदेहेषु पतिसूयका पानहं दुष्टता क्रूरान् संसारेषु राधमान् क्षिपाप्यजस्त्रमसुराभान् सुरयोनिषि आसुरीं योनिमापन्ना मूढा जन्मनि मामपत्यैव कौन्तेतो जान्यधमां गतिं त्रिविधं नरकस्येदं द्वारणान् समात्मनः कामक्रोधतालोभ तस्मादितं त्यजेत् एवं विमुक्त कौन्तेय तमद्वारेव निर्वनः आचत्यात्मनः श्रेयस्ततो यथा याति परां गतिं न शास्त्रविदमुच्छिष्टा वर्तते कामकारतः अससिद्धिमवाप्नोति न सुखं न परां गतिं तस्माच्चातं प्रमाणं ते कार्याकारव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहारसे ओं दश श्रीमद् देवासुरमद्विभागो नाम षोडशोऽध्यायो विश्रामः सप्तशोऽध्यायः। बोले श्रीमद् भगवत गीता मैया की जय। अर्जुनोवाच ये शास्त्रविदमत्सुत्य यजन्ते श्रद्धयान्विता तेषां निष्ठा दुःखा कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवानुवाचो त्रिविधा भवति श्रद्धा दुहिना स्वस्वभावजा सात्विकी राजसी चैव तापसी शृणु सत्त्वानुरूपता सर्वस्य श्रद्धा भवति भारत श्रद्धामयूयं पुरुषो न चेत् एव च हन्ति सात्विका देवानच्छा राजसा प्रेतान् भूतगणाश्चान्ये जनन्ते तामसा जनाः अशास्त्रभीतं घोरं तप्यन्ते तपोजनाः दम्भाहंकार संयुक्ता कामरागबलान्विताः कर्षयन्त शरीरस्थं भूतग्रामचेतसः मा चैवान्त शरीरस्थं तावद्विनाशुरसुनश्चिदान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञसपदार्था ज्ञानदानं तेषाभेदमिमं शृणुः आयुसत्त्वबलारोग्य सुखकीर्तिवर्धना तस्या हृद्या आहारा सात्विकप्रियाः कटबुलमर्दादिष्टारुचिर्विदाहिताः आहारा राजसश्रेष्ठा दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपूर्यसितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियाम् अफलाकाञ्च यज्ञो विधीये दृष्टो यद्युज्यते यष्टव्यमवीति च मनः समाधाय सात्विकः अभिसन्धाय संधाय तो फलं दम्भातमपेयेच्छैव यत् युज्यते भरतश्रेष्ठा तं यज्ञं विद्धि राजसं विधिहीनमसृष्टानं मत्रिहीनमदक्षिणां यद्दावृहितं यज्ञं तामसं प्रचक्षसे देवद्वजगुरु प्राज्ञ पूजनं शौचमर्जवां ब्रह्मचर्यं महिंसां च शारीरं तपोच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाग्मयं तपोच्यते मनःप्रसादसंयत्वं मौनमात्मनिग्रह भाव संशुद्धिरत्तेजा तत्तपो मानव समुच्यते सद्या परया तत्तं तपस्त्रविधं नरये अफलाकाञ्च विद्युक्ते सात्विकं परिचक्षसे तत्कारमान पूजार्थं तपोदम्भेन चैव यत् खेदः प्रोक्तं आयसं चलमध्रुवां मूढगृहेणात्मनो यत्पीडया कृते तपः परिस्योत्साधनार्थं मातमामृतयात्मृतं दातव्यमिति यद्दानं दीयते नुपकारिणे देशे काले च पात्रे च तद्दानं ता सात्विकं स्मृतां यत्तो प्रत्युपकारार्थं फलमुत्य
यस्मान्मुत पुनः वे च फलकृष्टं दद्धानं राज संस्मृताम् अदेशकाले यद्दानो पात्रेभ्यः दीयते असत्कृतम् अज्ञातं तत्तामदुदातरम् ओम तत्सद्वे निर्देशो ब्रह्मस्त्र विविधस्मृता ब्रह्मणा तेन वेदास्य यज्ञाश्च वेदा पुराः तस्मादो मृत्युताहृत्य यज्ञदान तपक्रियाः प्रवर्तन्ते विधानोक्ता सत्यं ब्रह्मवादिनां तदन्तं संधाय फलं यज्ञ तपक्रिया दान क्रियाश्च विविधा क्रियन्ते मोक्षकांक्षिभिः सद्भावे साधुभावे च सदित्ते तपयुज्यते प्रशस्ते कर्मणि सदा सद्शब्द पार्थ युज्यते यज्ञे तपसि दाने च स्थिति सदित्योच्यते कर्म चैव वित्ते विधीयते असद्यावतं दत्तं तव तपस्तप्तं कृतं च यत् अजितो पृच्छते पार्थं च तत्प्रेत्य नूह्यः संवादे अद्राते विवाह योगी चतुर्थोऽध्यायः। बोले श्रीमद्भगवद्गीता मैया की। ओम अधाष्टादशोऽध्यायः। अर्जुनवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदुताम् त्यागस्य ऋतिकेशः पृथक्केषु निषूदनां काम्यान् क्रमणान्। श्रीभगवानुवाच काम्यान् क्रमणान्यासं संन्यासं कवयो विदुः सर्वकर्म फलत्यागं प्रास्त्यागं विचक्षणाः। ओम त्याज्यं देशो विदत्येके कर्म प्राहु मनीषिणः यज्ञदान तपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतः सप्तमः त्यागो हि पुरुषव्याघ्रतविदः सप्तकृतितः यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थं निश्चितं परमुत्तमम् नियतस्तु संन्यासक्रमणोनुपपद्यते मोहास्तस्य परित्यागो तामसो परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशः भयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुनः संगं त्यक्त्वा फलं चैव सत्याग सात्विको मतः नतिष्ठे कुशलं कर्म कुशले नानुषिज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहवृतासक्त्यं त्यक्तुं कर्माणि शेषतः यस्तु कर्मफलत्यागी सत्यागी त्याविधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणा फलं भवत्यत्यागिनां प्रत्यनुसन्न्यासिना क्वचित् पश्येतानि महाबाहु करणकारणानि निबोध मे साङ्ख्यकृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानतः कर्ताकरणं च पृथक् विधा विधिज्या पृथक् चैवादेव चैवास्त्रपञ्चकाम् शरीरवान् कृत्वा कर्म प्रारभते नरः न्यान्यं वा विपरीतं मा पश्येति यस्य हेतवः अत्रैव विंशति कर्तारमात्मानं केवलं तु यः पश्यन्ति कृतबुद्ध्यात्वान् न पश्यन्ति दुर्मतेः यस्य जाग्रतो भावो बुद्धिर्यस्य न लिप्यते हत्वा विषाय मां लोकान् न हन्ति च न विद्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना कर्मणं कर्तेति त्रिविधा कर्मसङ्ग्रह ज्ञानं कर्म च कर्ता च तद्देव गुणभेदतः प्रोच्यते गुणसङ्गानि तान्यपि सर्वभूतेषु येनैकं भावः विदिच्यते अव्यक्तं व्यक्तेषु तद्ज्ञानं गिद्ध सात्विकं पृथक्त्वेव तु यज्ञानं ज्ञाना नानाभावं पृथग्विधान् वेत्ति सर्वेषु भूतेषु तद्ज्ञानं विद्धिराजसाम् यत्तु विस्मेदनस्कारे सक्तमेतु हतेतुकाम् अवत्तत्वार्थपत्रत्यादत्तामन्तुदाहृतम् नेतं सङ्ग्रहितमरागद्वेषदकृतम् अफलापेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साङ्कारेण वा पुनः क्रियते बहुलायासं तत्राज समुदाहृतम् अनुबन्धं क्षयं हिंसामनवेच्छ च पौरुषां मोहादारभ्यते कर्म यत्तत्तावमुच्यते मुक्तसङ्गो न हम्बादि सत्योत्साहसन्मितः सिद्धिर्निर्कारः कर्ता सात्विकोच्यते रागी कर्म फलप्सेतो लब्धो हिंसात्मको शुचि हर्षशोकान्वितः कर्म राजसः परिकीर्तितः आयुक्तः प्राकृतः स्तब्धः शठो नैत्कृते कोलसः विषादी दीर्घसूत्रे च कर्ता तामस उच्यते बुद्धेभेदं दितेश्चैव गुणतस्त्रिविधं शृणु उच्यमानमशेषेण पृथक्तेन धनञ्जयः प्रीतिं च निवृत्तिं च कार्याकार्यो भावहे मन्दं मोक्षं तवेत्तिं च बुद्धिः सा पार्थ सात्विकी या धर्मं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वाध्यानपरीताश्च बुद्धिः सा पार्थ तामसी हित्वा या धारयते मनः प्राणेन्द्रियक्रिया योगिना व्यभिचारिण्या धृतिः सा पार्थ सात्विकी या तु धर्मकामाना धन्या धारयते दुर्नः प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी या स्वप्नं भयं शोकं विषादं पदमेव च मदमेव च न विमुक्तेषु धर्मेता सा पार्थ तामसी सुखं दाने त्रिविधम्
शृणु मे भरतर्षभः अभ्यासाद्रमते यत्र दुःखानं निगच्छति अत्तदग्रे समिव प्रणम परिणामे वृतोपमाम् असुखं सात्विकं प्रोक्तमात्मबुद्धि प्रसादजाम् विषयोन्द्र संयोगादित्यदुग्रे वृतोपमम् परिणामे समिव तत्सुखं राजसंस्मृताम् अदग्रे चानुबन्धे च सुखं मोहनमात्मनः निन्द्रालस्य विमादोत्थं तत्तामसुधामृतं न तस्ति पृथिव्यामां दिपि देवी सुवा पुनः सत्त्वं प्रकृति जैर्मुक्तम् इति तद्विगृणैः ब्राह्मण क्षत्रिय विशाशूद्राणां च परन्तपः कर्माणि प्रवृत्तानि स्वभाव प्रभुडो गुणैः समूद्धमस्तपःशौचं धान्तिदार्जममेव च ज्ञानविज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतश्छात्रं सिद्धे चात्मपलायनं दानमीश्वर भावश्च छात्रं कर्म स्वभावजं कृषि गौरक्ष वाणिज्यं वैश्य कर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभृत संसिद्धिं लभते नरः स्वकर्मानुत सिद्धिमिदा विन्दते तच्छृणु अतः प्रवृत्तिभूतानां येन सर्वमिदं तथा स्वकर्मार्थमवच्छित्त सिद्धिमिन्दते मानवः श्रेयान् स्वधर्मो द्विगुण परधर्मानुष्ठितात् स्वभाव नियतं कर्म कुर्वन्यां किलबिषां सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण दुर्विनाग्रनिर्व्यासवृता असक्तबुद्धि सर्वत्र जितात्मा विगतस्प्रियः नैष्कर्म सिद्धिं परमा सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यदा ब्रह्मदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या पराः बुद्ध्या विशुद्धा युद्धो युद्धानुगम्य च दानुशृन्तरागदेशो विमुक्त सेवी लब्धादिमानसः ध्यान योग परो नित्यं वैराग्यं समुपाश्रितः अहंकार बलं दर्प कामं क्रोधं परिग्रहं विमुचनं शांतो ब्रह्म भूयाय कल्पते ब्रह्मभूत प्रसन्नात्मान सोचति कांचने सम सर्वेषु भूतेषु मद्भक्ति लभते परां भक्त्या मां विजानाति यामन्यस्य तत्त्वतः अतो मां ततो ज्ञात्वा विशते तदन्तरः सर्वकर्माण्यपि सदा कुर्वाणो मद्वाप्यः मत्प्रसादात् वाप्नोति शाश्वतं पदमभ्याम् एषा सर्वकर्माणि मयि सन्निधत्परं मत्परः बुद्धियोगमुपासित्य मच्चित्तं तत् सततं भव मच्चित्तः सर्वसुरुगाणि मत्प्रसादार्थसति अतजैव तुम कर्माणि सुतिमन्धान्यते अदराकारमाश्रित्य मन्यसे मिथ्यैष सायस्ते प्रगतस्त्वानियोच्छति स्वभावजेन कौन्तेय निबन्धः स्वेन कर्मणा कर्तुनेच्छसे यन्मोहात् करिष्यन् वसोऽपि तथा ईश्वरः सर्वभूतानां हृदये से जुनतिष्ठते भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत अल्पप्रसादा परां शान्तिस्थानं शाश्वताम् एते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया वसते दशेषेण अदेच्छसिता कुरु सर्वगुह्यतमं भूय शृणु मे परमं वच इष्टोऽसि मे दृढमते ततो विच्छामि मे हितां मनमनावधमतो मध्याजीवां नमस्कुरु मामेवैश्य सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नातपस्काय न भक्ता नाभक्ताय कदाचन नासुदुर्वाच्यं योऽभ्यसूयजे सूयते यदं परमं गुह्यं मद्भक्ते सुधास्यते भक्तिमया पराकृत्वा मामेव संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भवतानवेदस्या धन्यप्रियतमो भुविः अध्येसते च इदं धर्म्य सर्वमादमा माययो मावयो ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः सिद्ध्वा बाणे सूर्यश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभालोकान् प्राप्नुयात् पुण्यकर्मणां कञ्चिदेतच्युतं पार्थं स्वयुकल्यन तेजसा कञ्चिदज्ञानसम्मोहावतिष्ठे धनञ्जयः अर्जुनोवाच नष्टो मोहस्मृतिलब्धा तत्प्रसादान् मयाच्युतः स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तवः ॐ सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम श्रौषः मद्भुतं रोमहर्षणां व्यासप्रसादाच्युतवान् ते तत् गुह्यमहं परमं तप योगं योगेश्वरा कृष्णात् साक्षात् कथयत् स्वयां राजान् संस्मृत्य संस्मृत्य संवादमिममद्भुतां केशवानुजुनयो पुण्यां इष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिर्ध्रुवा नीतिर्मतिर्ममः। ओम तत् श्रीमद्भगवद्गीतायां योगशास्त्रे कृष्णा संवाद मुख संन्यास योगो नाम सुध्यान्यः।
बोले गीता मैया की जय। श्रीमद् भगवत गीता मैया की जय। श्रीमद् भगवत गीता का पाठ विश्राम हुआ। आपके ऊपर माँ गीता की कृपा हमेशा बनी रहे। देखिए, शास्त्रों में विधान है, धर्म क्षेत्रे कुरुक्षेत्रे नाम समवेतायुत्सव माम का पांडवाश्चैव किम कुर्वत संजय। श्रीमद् भगवत गीता, आज गीता जयंती का पावन पर्व है और आज के दिन ही भगवान कृष्ण ने अर्जुन को महाभारत के युद्ध में गीता जी का ज्ञान प्रदान किया। तो आज ऐसे उत्तम दिन आप सबने गीता जी का पाठ श्रवण किया। आपके ऊपर भगवान की कृपा हमेशा बनी रहे, ऐसी हम भगवान से प्रार्थना करते हैं। बोले श्रीमद् भगवत गीता मैया की जय। जय जय श्री राधे।